वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे अस्मिन् 21तमं सत्रम् एतदस्ति। पूर्वतनसत्रे वयं शुद्धिकौमुदी पुस्तकस्य 670तमं पृष्ठं परिशीलयन्तः आस्म। तस्मिन्नेव पृष्ठे 670तमे पृष्ठे अन्तिमं वाक्यम् इदमस्ति। चिन्तनाय स्वीकृतम् अन्तिमं वाक्यम् इदमस्ति। कार्यस्य सफलतायै विशेषप्रयत्नः करणीयः। एवं वाक्यमस्ति। विशेषप्रयत्नः इति प्रयोगः न दोषाय। प्रयत्नविशेषः इत्यपि प्रयोगः कर्तुं शक्यः। विशेषप्रयत्नः इति वा प्रयत्नविशेषः इति वा उभयतापि प्रयोगः कर्तुं शक्यते। किन्तु अत्र इदानीं कश्चन विचारः क्रियते। प्रथमं तु पूर्वपक्षः उपस्थाप्यते। एवं भवितुं नार्हति इति कथनं पूर्वपक्षः। अन्ते सिद्धान्तः श्राव्यते। कथम् इति चेत् विशेषप्रयत्नः इत्यत्र प्रयत्नः विशेष्यं, विशेषः इति तु विशेषणं। किन्तु विशेषपदं तु धर्मबोधकं। विशेषशब्दः धर्मं बोधयति। अतः तद् विशेषणं भवितुं न अर्हति। विशेषणयुक्तः भवति विशिष्टः, स च भवति धर्मिबोधकः। अतः विशेषेण सहितः विशिष्टः, अतः विशिष्टः प्रयत्नः इत्येव प्रयोगः साधुः इति केषाञ्चित् कथनम्। अतः एव मया पूर्वपक्षः इति उक्तमस्ति। किन्तु सिद्धान्तं वदति ग्रन्थकारः तत् असत्, तथा न चिन्तनीयं, तत् असमीचीनं। किमर्थम् इति चेत् विशेषपदं पुल्लिङ्गवाची धर्मपरम् एव इति तु सत्यं। वयं धर्मपरत्वेन सर्वत्रापि विशेषशब्दस्य प्रयोगं कुर्मः। अत्र कः विशेषः अस्ति? कश्चिद् वाग्विशेषः इत्यस्ति किल। तत्र सर्वत्र विशेषशब्दः धर्मपरः, तथा अर्थं तु वयं जानीमः एव। वैशिष्ट्यादयः अर्थाः तस्य। किन्तु धर्मपरत्वमात्रमेव तस्य न अर्थः, धर्मिपरत्वम् अपि अस्ति। उदाहरणं पठित्वा अनन्तरं स्पष्टं करोमि। एतद्विषये कालिदासस्य प्रयोगः यथा शशामवृष्ट्यापि विना दवाग्निः आसीत् विशेषा फलपुष्पवृद्धिः। रघुवंशे द्वितीयसर्गे एवं वर्णनं कृतमस्ति। यदा रघुमहाराजः अरण्यं गतवान् तस्मिन् अवसरे वृष्ट्या विनापि अरण्ये यः अग्निः आसीत् सः अग्निः शान्तः अभवत्। सर्वत्रापि अरण्ये विशेषा फलपुष्पसमृद्धिः आसीत्। तो विशेषा इति अत्र अस्ति विशेषणं, फलपुष्पवृद्धिः इति विशेष्यं। तो विशेषा इति तु अत्र धर्मी अस्ति। अत्र विशेषशब्दः धर्मिपरत्वेन एव प्रयुक्तः इति तु स्फुटम्।
एतस्मात् विशेषशब्दः धर्मिपरं प्रयोगम् अर्हति इति सिद्धम्। अतः एव लोके विशेषप्रयत्नः, विशेषवार्ता, विशेषकार्यक्रमः इत्यादयः प्रयोगाः क्रियमाणाः दृश्यन्ते। ते च प्रयोगाः साधवः एव। एतेन किं सिद्धम् अभवत् इति चेत् वयं विशेषशब्दमपि विशेषणत्वेन अपि प्रयोक्तुं शक्नुमः। अत्र एतेषु त्रिषु शब्देषु समासः कृतः अस्ति। विशेषप्रयत्नः, विशेषवार्ता, विशेषकार्यक्रमः इति। यदि वयं विग्रहरूपेण वदामः चेत् विशेषः प्रयत्नः, मया एतदर्थं विशेषः प्रयत्नः करणीयः अस्ति, विशेषः अभ्यासः करणीयः इति वक्तुं शक्यते। तथैव एषा काचित् विशेषा वार्ता, विशेषा चिन्ता मां बाधते। अत्र विशेषशब्दः विशेषणत्वेन अस्ति स्त्रीलिङ्गे। एवमेव नपुंसकेपि विशेषम् इति वक्तुं शक्यते। शुद्धिकौमुदी इति तु विशेषं किञ्चन पुस्तकम्, विशिष्टं पुस्तकम् इति तु अस्त्येव, तत्र अस्माकं संशयः न भवति। किन्तु विशेषं किञ्चन पुस्तकम् इत्यपि प्रयोगः भवितुम् अर्हति। अतः विशेषशब्दः विशेषणत्वेन त्रिषु लिङ्गेषु अपि प्रयोक्तुं शक्यः इति निर्णयः। अग्रिमं वाक्यमस्ति, अत्र न कापि विशेषता। अत्र न कापि विशेषता। विशेषता इति प्रयोगः न दोषाय। किमर्थम् इति चेत् इदमिदानीम् उक्तमस्ति, विशेषशब्दः धर्मिपरः अपि अस्ति इति पूर्वमपि उक्तमेव, इदमिदानीम् उक्तमस्ति। विशेषस्य भावः विशेषता। भावार्थे तस्य तस्य भावः त्वतलौ इति सूत्रेण तल् प्रत्ययः। विशेषस्य भावः विशेषता, मनुष्यस्य भावः मनुष्यता इत्यादिकं यथा अस्ति तथा विशेषस्य भावः विशेषता। तल् प्रत्ययः यदि क्रियते तलन्तं स्त्रियां, तलन्तानि रूपाणि यानि सन्ति सर्वाणि अपि स्त्रीलिङ्गे प्रयुज्यन्ते। मानवता, विशेषता यत्किञ्चित्, तस्मात् कारणात् विशेषता इति प्रयोगः कृतः अस्ति। अतः विशेषता इति सिद्धम्। अतः तस्य भाषणे काचित् विशेषता मया श्रुता अथवा मया अनुभूता इति प्रयोगः क्रियते चेत् उत्तमः एव प्रयोगः, विशेषता इति। अग्रिमम् अस्ति, अग्रिमाणि त्रीणि वाक्यानि सन्ति युगपत् चिन्तनाय स्वीकृतानि। एतत् कार्यं नितरां कष्टकरं। प्रथमं वाक्यं, कष्टं कार्यं मया कृतं। भवतः गमनं मम कष्टाय कल्पेत। एवं त्रीणि वाक्यानि युगपत् चिन्तनाय स्वीकृतानि सन्ति अत्र। उपरि त्रीणि वाक्यानि सन्ति। त्रिषु अपि वाक्येषु कष्टशब्दः प्रयुक्तः अस्ति। प्रथमे वाक्ये कष्टशब्दः धर्मपरः। एतत् कार्यं नितरां कष्टकरम् इत्यत्र कष्टशब्दः धर्मपरः अस्ति। कष्टं करोति इति कष्टकरः,
एतद् कार्यं नितरां कष्टकरम् इत्यस्ति किल, कष्टं करोति एतद् इति अर्थः। द्वितीये वाक्ये तन्नाम कष्टं कार्यं मया कृतम् इत्येतस्मिन् द्वितीये वाक्ये कष्टशब्दः कार्यस्य विशेषणम् अस्ति। कीदृशं कार्यं? कष्टं कार्यम्। अतः कष्टम् इति तु कार्यम् इत्यस्य विशेषणम् अस्ति। तस्मात् तद् धर्मीपरम्। धर्मी एव विशेषणं भवति। कस्यचित् व्यक्तेः विशेषणं दातव्यं चेत् विशेषणमपि तादृशमेव भवेत्, धर्मी एव भवेत्। तृतीये वाक्ये भवतः गमनं मम कष्टाय कल्पेत। तृतीये वाक्ये कष्टशब्दः धर्मपरः अस्ति। मम कष्टं, कष्टम् इत्येषः धर्मः भवति, कष्टाय कल्पेत। एवं तर्हि कष्टशब्दः धर्मीपरः उत धर्मपरः इति प्रश्नः भवति। कष्टं कार्यम् इति प्रयोगः भवितुम् अर्हति उत कष्टकरं कार्यम् इत्येव प्रयोगः साधुः इति प्रश्नः इदानीम्। उत्तरं तु उभयथा इत्येव उत्तरम्। उभयतः अपि प्रयोक्तुं शक्यम् इति। कथम् इति चेत् कष्टशब्दस्य धर्मपरत्वे न कस्यापि विप्रतिपत्तिः। मम बहु कष्टं भवति, एवं धर्मपरत्वेन प्रयोगे कस्यापि विप्रतिपत्तिः न भवति। धर्मीपरत्वं किम् अस्ति इति प्रश्नः भवति। धर्मीपरत्वं किम् अस्ति इत्यस्ति बहूनां सन्देहः। किन्तु धर्मीपरत्वम् अपि तस्य अस्ति एव। प्राचीनप्रयोगाः यथा, प्रयोगः न प्रयोगाः इति। यथा एकः प्रयोगः अस्ति, बन्धनानि च कष्टानि परप्रेष्यत्वमेव च इति मनुस्मृतेः प्रयोगः। बन्धनानि कष्टानि, बन्धनानि इति विशेषणं भवति चेत् कष्टानि विशेष्यं भवति। तो कष्टानि इति विशेषणम् इति स्वीकुर्मश्चेत् बन्धनानि इति तु विशेष्यम् इति भवति। आहत्य तु अत्र धर्मीपरत्वमेव अस्ति। अग्रिमम् उदाहरणमस्ति, कष्टमाहुररिं बुधाः। बुधाः अरिं कष्टम् आहुः। पंडिताः शत्रुं कष्टम् इति वदन्ति। एतदपि मनुस्मृतौ अस्ति इति। अमरकोशः वदति, स्यात् कष्टं कृच्छ्रमाभीलं त्रिष्वेषां भेद्यगामि यत् इति अमरकोशस्य वचनं। कष्टादिषु शब्देषु यत् द्रव्यगामी नाम धर्मीपरं यदस्ति तत् त्रिषु लिङ्गेषु भवति इति तस्य तात्पर्यम्। तर्हि त्रिषु लिङ्गेषु अपि तस्य प्रयोगः भवितुमर्हति। कष्टः, कष्टं, कष्टा इति त्रिषु लिङ्गेषु अपि तस्य प्रयोगः भवितुम् अर्हति। क्षन्तव्यम्। तस्मात् कष्टशब्दः धर्मीपरः अपि। अतः कष्टकरं कार्यं कष्टं कार्यम् इति उभयतः अपि प्रयोगः साधु एव। यदि कष्टकरं कार्यम् इत्येवं रूपः प्रयोगः तु आधिक्येन दृश्यते लोके। कष्टकरं कार्यम् इति, कष्टं कार्यम् इति कश्चन वदति चेत् सः दोषः इति न वक्तव्यम्। तर्हि यदि
स्त्रीलिङ्गशब्दः भवति तादृशं किञ्चित् निद्रा कष्टकरी न भवति कस्यापि, तथापि यदि निद्रा इति विशेष्यम् अस्ति चेत् कष्टकरी निद्रा इति प्रयोगः, स्त्रीलिङ्गे तथा प्रयोगः करणीयः। कष्टकरः विषयः पुल्लिङ्गे तत्तु भवितुम् अर्हति एव। त्रिष्वेषां भेद्यगामि यत् इति वदन् अमरटीकाकारः सुधाकारः सुधाव्याख्याने दुःखासेवा दुःखः सुतः निर्गुणः सर्वं दुःखं विवेकिनः इति त्रीणि वाक्यानि उदाहरति। तस्मात् दुःखशब्दः धर्मिपरः अस्ति इति ज्ञायते। यथा दुःखशब्दः धर्मिपरः अस्ति तद्वदेव कष्टशब्दः अपि धर्मिपरः अस्ति इति निर्णयः। तस्य धर्मपरत्वे तु न कस्यापि सन्देहः। इदानीं कष्टशब्दसदृशः एव दुःखशब्दः इति कृत्वा तत्रापि एषा एव जिज्ञासा इति कृत्वा तेन सह एषः शब्दः अपि दत्तः अस्ति। दुःखशब्दस्य विषये धर्मिपरत्वेन दुःखशब्दस्य प्रयोगविषये प्राचीनम् उदाहरणं दर्शितमस्ति। प्राचीनप्रयोगः यथा सुसुखा न च दुःखा सा न शीता न च धर्मदा घर्मदा न च घर्मदा इति हरिवंशस्य प्रयोगः। तत्र दुःखा इति धर्मिपरत्वेन प्रयोगः कृतः अस्ति स्त्रीलिङ्गे। अग्रे भेकाभः पीड्यते दुःखैः शोणितक्षयसम्भवैः इति अन्यत् उदाहरणं दर्शितमस्ति भावप्रकाशग्रन्थस्य। दुःखैः रोगैः इति तट्टीका। अत्र भेकाभः पीड्यते दुःखैः इत्यस्ति। दुःखैः इति शब्दस्य अर्थः दुःखैः रोगैः इति अर्थः। टीकायां तस्य स्पष्टता कल्पिता अस्ति दुःखैः रोगैः इति। तस्मात् कारणात् दुःखशब्दस्यापि धर्मिपरत्वेन अत्र प्रयोगः कृतः अस्ति इति ज्ञातुं शक्यते। तर्हि अन्ततो गत्वा निर्णयं वयम् एवं स्मर्तुं शक्नुमः। कष्टशब्दस्य वा दुःखशब्दस्य वा सुखशब्दस्य वा धर्मिपरत्वेनापि प्रयोगः अनुमतः अस्ति। केवलं धर्मपरत्वेन न धर्मिपरत्वेनापि प्रयोगः वैयाकरणैः अङ्गीकृतः अस्ति। बहूनि प्राचीनानि उदाहरणानि अपि तद्विषये दृश्यन्ते इति। अग्रे गच्छामः। इदानीं पुनः कश्चन विशिष्टः शब्दः स्वीक्रियते। अत्र काचित् महती जिज्ञासा अस्ति। विवरणमपि किञ्चित् अधिकमेव दत्तम् अस्ति। सावधानं परिशीलयामः। तेन फलार्थः खादितः। तेन अर्धफलं खादितम्। प्रथमं वाक्यमस्ति फलार्धः खादितः। द्वितीयं वाक्यमस्ति अर्धफलं खादितम्। अत्र स्थितम् उभयविधम् अपि वाक्यं शुद्धम् एव। आदौ अर्धशब्दस्य स्वरूपं ज्ञातव्यम् अस्माभिः। अर्धशब्दविषये सम्यक् वयं ज्ञानं प्राप्नुमः। सः समांशवाची अंशसामान्यवाची इत्येते द्विधा अस्ति। समशब्दः द्विधा अस्ति। प्रथमः अर्धशब्दः, समशब्दः न अर्धशब्दः।
प्रथमः अर्धशब्दः समांशवाची। किंचन वस्तु अस्ति, भागद्वयं क्रियते, उभयत्रापि समानः भागः अस्ति चेत् 100 रूप्यकाणि सन्ति, विभागः क्रियते, एकत्र 50 रूप्यकाणि, अन्यत्र 50 रूप्यकाणि। एवं यत्र विभागः अस्ति, समांशवाचित्वम् अस्ति चेत् सः एकः अर्थः। द्वितीयः अर्थः अस्ति अंशसामान्यवाची। अंशसामान्यवाची नाम मुख्यं यदस्ति, फलं यदस्ति, तत्र कश्चन भागः 50% एव भवेत् इति नास्ति, किञ्चित् अधिकं न्यूनं भवितुमर्हति। अंशसामान्यवाची तथापि अर्थशब्दः अस्ति। समे अंशे अर्थशब्दः नपुंसकलिङ्गः एव। यदा भागद्वयं सम्यक् कृतं भवति, समानः अंशः उभयत्रापि भवति चेत् समे अंशे अर्धशब्दः नपुंसकलिङ्गः एव। अंशसामान्यवाची तो पुंसि नपुंसके वा, पुल्लिङ्गेऽपि भवितुमर्हति, नपुंसकलिङ्गेऽपि भवितुमर्हति। अत्र अमरकोशप्रामाण्यं यथा वा पुंस्यर्धे अर्धं समेंशके इति। तत्र भित्तं शकलखण्डे च वा पुंस्यर्धोर्धं समोंशके इत्यस्ति। तत्र भित्तं, शकलं, खण्डं, तदनन्तरम् अर्धशब्दः पुंसि, एते सर्वेपि खण्डः अथवा खण्डम् इति अर्थं यच्छन्ति पुंसि चेत्। समे अंशके अर्धशब्दोऽपि अस्ति अग्रे अर्धं, किन्तु तस्मिन् अर्थे तु समान अंशद्वयमस्ति चेत् अर्धशब्दस्य नपुंसकलिङ्गत्वमेव। एतद्विषये भाष्ये एवं लिखितमस्ति, समप्रविभागे नपुंसकलिङ्गः अर्धशब्दः, समानः प्रविभागः, किंचित ईशन्मात्रेणापि तत्र भेदः नास्ति, तथा अस्ति चेत् अर्धशब्दः नपुंसकलिङ्गे। अंशसामान्यवाची तो पुल्लिङ्गः इति तत्र उक्तमस्ति भाष्ये। अमरकोशे तो पुंसि अथवा कदाचित् नपुंसकलिङ्गेऽपि भवितुमर्हति, पुंसि वा इत्यस्ति। इतोपि विवरणम् उच्यते, यदा किमपि वस्तु छिद्यते, कर्त्यते, विदार्यते वा, तदा भागद्वयं भवति एव। उभौ अपि भागौ समानाकारकौ यदा भवतः तदा अर्धम् इति नपुंसकलिङ्गविशिष्टस्य प्रयोगः। यदा भागयोः समता नास्ति, एकत्र किंचित् अधिकम् अन्यत्र किंचित् न्यूनम् एवं किमपि भवति चेत् तदा अर्थः इति पुल्लिङ्गप्रयोगः। समानता अस्ति चेत् अर्धम् इति नपुंसकलिङ्गस्य एव प्रयोगः करणीयः। कश्चन भेदः अस्ति चेत् तदा तु पुल्लिङ्गशब्दस्य प्रयोगः। नपुंसकलिङ्गवाची अर्धशब्दः नाम अर्धम् इत्येतत् प्रथमा तत्पुरुषसमासं प्राप्नोति। अर्धं नपुंसकम् इति सूत्रम्, अर्धं नपुंसकम् इति पाणिनिसूत्रमस्ति। तेन तद् प्रथमा तत्पुरुषसमासं प्राप्नोति। अर्धशब्दस्य पूर्वनिपातः उपसर्जनसंज्ञत्वात् प्रथमा निर्दिष्टं समासे उपसर्जनम् इति सूत्रमस्ति। उपसर्जनं पूर्वम्, अतः अर्धफलम् इति प्रयोगः। अर्धशब्दोऽपि अस्ति, फलशब्दोऽपि अस्ति। पूर्वं कस्य शब्दस्य प्रयोगः करणीयः इति चेत् अर्धशब्दस्यैव पूर्वं प्रयोगः करणीयः इति
उपसर्जनं पूर्वम् इत्यादिना अर्धशब्दस्यैव पूर्वं कथनम् उचितम् इति। अतः अर्धफलम् इति प्रयोगः। अत्र अर्धशब्दः समांशवाची एव स्यात् इति स्मर्तव्यम्। समानम् अंशमेव, अंशद्वयमस्ति, तत्र एकम् अंशं बोधयति चेत् तदा एव अर्धम् इति प्रयोगः। अर्धम् इति सः शब्दः पूर्वं प्रयोक्तव्यः इति स्मर्तव्यम्। यदि अर्धशब्दः समांशवाची न, तर्हि फलस्य अर्थः फलार्थः। इदानीं पश्यन्तु, अर्धशब्दस्य प्रयोगः फलार्थः अग्रे कृतः अस्ति। पूर्वं तु अर्धं फलं पूर्वं प्रयुक्तमस्ति। यदि अर्धशब्दः समांशवाची न, तर्हि फलस्य अर्थः फलार्थः इति षष्ठी तत्पुरुषसमासः। षष्ठी तत्पुरुषस्थले अर्धशब्दः अंशसामान्यवाची। अंशसामान्यम् इत्युक्ते शकलम् इति अर्थं ददाति, तत्र समानं परिमाणं भवेत् इति नास्ति। समांशवाची न इति स्मर्तव्यम्। इदानीं सर्वम् उक्त्वा इतोपि कश्चन संशयः स्यात् इति कृत्वा चित्ररूपेणापि ग्रन्थकारः किञ्चित् दर्शयति। एतदत्र उक्तं भवति, अर्धशब्दः द्विधा अस्ति, समांशवाची अंशसामान्यवाची च इति। समांशवाची अस्ति चेत् अर्धशब्दः नपुंसके, अधः लिखितमस्ति अर्धम् इति रूपम्। अनन्तरमस्ति प्रथमा तत्पुरुषसमासं प्राप्नोति। उदाहरणं भवति अर्धफलं। किमर्थं? प्रथमानिर्दिष्टम् उपसर्जनम् इति कृत्वा तदिदानीं पूर्वम् आगच्छति। अतः अर्धफलम् अथवा अर्धं फलस्य। एवमेव अंशसामान्यवाची अस्ति चेत् पुंसि भवति, अर्धः इति रूपं भवति, षष्ठी तत्पुरुषसमासं प्राप्नोति। उदाहरणार्थमस्ति फलार्थः, विग्रहवाक्यं तु तस्य फलस्य अर्थः। एवम् अर्धशब्दविषये किञ्चित् अधिकं ज्ञातव्यम् अस्ति। इतोपि न समाप्तम्, अग्रेपि अस्ति। अतः पुनः लिख्यते, तेन अर्धं फलं खादितं। पूर्वोक्तम् उदाहरणद्वयमपि न। फलार्धं खादितवान् इत्यपि न वदति, अर्धफलं खादितवान् इत्यपि न वदति, अर्धं फलं तेन खादितम्, अर्धं फलं तेन खादितम्। अर्धं फलम् इति प्रयोगः अपि साधुः एव। अर्धं फलम् इति प्रयोगः असाधुः स्यात् इति कश्चन भ्रमः भवितुम् अर्हति। भ्रमः भवितुम् अर्हति। तत्र कारणं तु अग्रे 80तमे पृष्ठे, अर्धशब्दः एकदेशवाची। एकदेशः नाम कस्यचित् वस्तुनः कश्चन अंशभागः, स एकदेशः इति कथ्यते। कटे उपविशति इति वाक्यमस्ति। कटे सर्वत्र सः न उपविशति। कुत्र उपविशति? कटस्य एकदेशे, एकस्मिन् कोणे। अतः एकदेशः इत्यर्थः। कश्चन भागः एव खलु इदमिदानीं वर्णनं कृतमस्ति। समानः अर्थः भागः अस्ति चेत् अर्धमिति वक्तव्यम्, अथवा एकदेशः इत्यस्ति चेत् अर्धः इति वक्तव्यम् इति उक्तमस्ति खलु। अर्थः अर्धं वा कश्चन भागः एव खलु। एकदेशवाची अवयविना अभेदेन संबंधं न अर्हति। अवयव अवयविनोः न अभेदेन संबंधः। एकः अवयवी अस्ति, अन्यः अवयवः अस्ति, तयोः अभेदेन संबंधः भवितुं नार्हति।
अतः अवयववाची शब्दः षष्ट्यन्तेन अवयविना अपि सम्बध्यते, षष्ट्यन्तेन सम्बन्धं प्राप्तुम् अर्हति। तस्मात् अर्धं फलस्य, अपरं कायस्य, पूर्वं कायस्य इत्यादयः प्रयोगाः सम्भवन्ति। व्याकरणे एतानि उदाहरणानि सर्वाणि दर्शितानि सन्ति। अर्धं फलम् इत्यत्र अर्धशब्दः विशेषणत्वेन प्रयुक्तः अस्ति। अर्धं फलं, फलम् इति विशेष्यम्, अर्धमिति विशेषणम्, एवं प्रयोगः कृतः अस्ति। अत्र अर्धशब्दः अवयवविशेषणत्वेन, फलं शब्दः अवयवी अस्ति। अनयोः अवयविनोः एकदेशवाची एकदेशिवाचिनोः सामानाधिकरण्यं नाम अभेदेन सम्बन्धः न युक्तम् इति भावः भवितुम् अर्हति। तस्मात् अर्धं फलम् इति प्रयोगः असाधुः इति चिन्तनं स्यात् कदाचित्। एतद् चिन्तनं सर्वथा अयुक्तम्। एतादृशं चिन्तनमेव सर्वथा अयुक्तम्। यतः महाभाष्यस्य एव प्रयोगः अस्ति। समानाधिकरणं समासो भविष्यति, अर्धं च सा पिप्पली च अर्धपिप्पली, अर्धं च सा पिप्पली च अर्धपिप्पली इति। परवल्लिंगं द्वन्द्वतत्पुरुषयोः इति सूत्रे, तस्य सूत्रस्य विवरणावसरे एवम् उक्तमस्ति। अत्र अर्धपिप्पल्योः सामानाधिकरण्येन प्रयोगः तु स्फुटः। अर्धं पिप्पली सामानाधिकरण्यमस्ति, एतत्तु स्फुटमेव अस्ति। भाष्यस्यैव प्रयोगस्य सद्भावात् एतादृशः प्रयोगः किं साधुः इति प्रश्नः एव न उद्भवति। भाष्ये एव एतादृशम् उदाहरणम् उक्तमस्ति। तस्मात् कारणात् अर्धं फलम् इत्यादयः प्रयोगाः शुद्धाः एव इति निर्णयः। तदा अपरः प्रश्नः उद्भवेत्। अवयव अवयविभावः अस्ति अर्धं फलम् इत्यत्र, तथा सति तयोः अभेदेन सम्बन्धः कथम्? फलम् इत्यस्ति तद् अवयवी अस्ति, अर्धम् इति यदस्ति तस्य अवयवः अस्ति, अतः तयोः अभेदेन सम्बन्धः कथम् इति प्रश्नः भवितुमर्हति। भाष्यव्याख्याने प्रदीपाख्ये, महाभाष्यस्य प्रदीपः इति व्याख्यानमस्ति, कैयटेन लिखितमस्ति। तत्र कैयटः लिखति अवयवे समुदायोपचारात् सामानाधिकरण्यम् इति। कौमुद्याः व्याख्यायां तत्त्वबोधिन्यां लिख्यते समुदाये दृष्टाः शब्दाः अवयवेष्वपि वर्तन्ते इति न्याया इति। तस्मात् सिद्धं यत् अर्धं फलम् इत्यत्र अवयव वाचिनी अर्धशब्दे अवयवित्वम् आरोप्य सामानाधिकरण्यं प्रतिपाद्यते इति। समास समये द्वयोरपि सामानाधिकरण्यम् अपेक्षितम्। एकत्र अवयवी अस्ति, एकत्र अवयवः अस्ति, तयोः सामानाधिकरण्यं नास्ति खलु इति प्रश्नः भवितुम् अर्हति। तथापि अवयवे अपि अवयवित्वम् आरोप्य सामानाधिकरण्यम् अंगीक्रियते। अतः अर्धं फलम् इत्यत्र अवयववाचिनि अर्धशब्दे अवयवित्वम् आरोप्य सामानाधिकरण्यं प्रतिपाद्यते इति। अतः अर्धं फलम् इति प्रयोगः अपि साधुः एव। अतः व्याकरणसम्बद्धाः केचन विशेषाः अधिकाः सन्ति। अत्र
सर्वम् अकस्मात् शिरसि प्रविष्टं न चेदपि चिन्ता करणीया नास्ति। वयम् एवं प्रकारेण त्रिविधं प्रयोगमपि कर्तुं शक्नुमः। कश्चन जनः फलार्धं खादति, अर्धफलं खादति, अर्धं फलं खादति, त्रिविधं प्रयोगमपि कर्तुं शक्नोति इति मथितार्थं वयं गृह्णीमः। पुनः अर्धशब्देन सम्बद्धमेव वाक्यद्वयं दर्शयति ग्रन्थकारः। सभायाम् अर्धजनानां व्यवहारः अशोभनः आसीत्। कश्चन सभाकार्यक्रमः प्रवर्तमानः आसीत्। 100 जनाः उपस्थिताः आसन्। तत्र 50 जनाः धूमपानं कुर्वन्तः वा किमपि अशोभनं व्यवहारं कृतवन्तः। कश्चन जनः वदन् अस्ति, सभायाम् अर्धजनानां व्यवहारः अशोभनः आसीत्। ग्रन्थकारः लिखति, एवं प्रयोगः न करणीयः। जनानाम् अर्धस्य इति प्रयोगः करणीयः। अर्धजनानां न, जनानाम् अर्धस्य व्यवहारः अशोभनः आसीत्। अर्धं नपुंसकम् इति समासविधायकं सूत्रम्। तत्र एकाधिकरणे इति पदं पूर्वसूत्रात् अनुवर्तते। तस्मात् अवयवी एकत्वसंख्या विशिष्टः चेदेव अयं समासः भवितुम् अर्हति। जनानाम् इत्यत्र बहुत्वं स्फुटम्, अतः प्रथमा तत्पुरुषस्य प्राप्तिः न संभवति। यदि षष्ठी तत्पुरुषः इष्यते तर्हि जनार्धस्य, जनानाम् अर्धस्य इति विग्रहः करणीयः इति प्रयोगः भवितुम् अर्हति। तर्हि जनानाम् अर्धस्य इति प्रयोगः भवितुम् अर्हति। तर्हि अर्धजनानाम् इति न वक्तव्यं, जनानाम् अर्धस्य व्यवहारः अशोभनः आसीत्। पुनः अर्धशब्दविषये अन्तिमं वाक्यम् 81तमे पृष्ठे अस्ति। अत्र अर्धफलानि दृश्यन्ते। अर्धफलानि दृश्यन्ते। पूर्वं यथा उक्तं तथा फलानाम् अर्धानि इति विग्रहवाक्यं यदि कथयामः तर्हि अर्धफलानि इति प्रयोगः असाधुः एव। तदा तु फलानाम् अर्धानि इति व्यस्तः एव प्रयोगः। दूरे दूरे लेखनं व्यस्तः प्रयोगः, सः एव श्रेयसे। तथापि अर्धफलानि इत्येतत् सर्वथा समर्थन अनर्हं तु न। आवश्यकता अस्ति चेत् समर्थनं कर्तुं शक्यते, इत्थं समर्थयितुं शक्यम्। अहं तथैव वदामि, वैयाकरणाः परमकारुणिकाः। यावत् शक्यं यत्र यत्र समर्थनं कर्तुं शक्यं तत्र समर्थनं कुर्वन्ति। इत्थं समर्थयितुं शक्यम्। अर्धं फलस्य अर्धफलम्, अर्धफलञ्च अर्धफलञ्च अर्धफलञ्च, अर्धफलम् इति यदस्ति तादृशानि त्रीणि सन्ति। अर्धफलञ्च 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 इति अर्धफलानि इति खण्डसमुच्चयः। अर्धार्धानामेव एकः समुच्चयः, समूहः अस्ति। तदा तु न असाधुता। अयं क्रमः सिद्धान्तकौमुद्याः तत्त्वबोधिनी टीकायामेव प्रदर्शितः अस्ति। एवं सति कदाचित् वयम् अर्धफलानि दृश्यन्ते इति प्रयोगं कुर्मः चेत् न दोषः। सुदीर्घं व्याख्यानं कृतम् अर्धशब्दस्य विषये। अग्रे अस्ति
अस्वस्थः सः ओषधिं सेवितवान्। ओषधिम् इति अस्थाने किं वक्तव्यं तर्हि? औषधम् इति प्रयोक्तव्यम्। औषधम्, अस्वस्थः सः औषधं सेवितवान्। ओषधिः इति शब्दः अस्ति। ओषधिः अन्यः, औषधम् अन्यत्। तयोः न समानार्थकता। ओषधयः व्रीह्यादयः भवन्ति। ओषध्यः फलपाकान्ताः इति अमरः। ओषधयः पेयाः न भवन्ति। ओषधयः सेवितुं योग्याः किन्तु पानयोग्याः न भवन्ति। ओषधयः पेयाः न भवन्ति। ओषधे रजातौ इति सूत्रेण अणि औषधम् इति रूपं सिद्धं भवति। तत्तु पानयोग्यम्। औषधं यदस्ति तद् पानयोग्यम्। कौमुद्यामपि ओषधे रजातौ इति सूत्रे वृत्तौ औषधं पिबति इति उदाहृत्य ओषधयः क्षेत्रे रूढाः इति उक्तम्। ओषधयः क्षेत्रे रूढाः भवन्ति। तेषाम् उपयोगं कृत्वा कदाचित् औषधस्य निर्माणं क्रियेत। अतः तस्मात् सिद्धं यत् पानयोग्यं तु औषधम्। क्षेत्रेषु वर्धमानः ओषधिः इति भेदः सुस्पष्टः। औषधं नपुंसके, ओषधिः पुंसि पुल्लिङ्गे। तर्हि यस्य कस्यचित् अस्वास्थ्यं भवति चेत् औषधं स्वीक्रियताम्, न तु ओषधिः। औषधं स्वीक्रियताम्। अस्मिन् पृष्ठे विद्यमानम् अन्तिमं वाक्यमस्ति। शब्दखण्डः एतस्मिन् वर्षे पठ्यविषयः अस्ति। तर्कशास्त्रे ग्रन्थे तर्कसङ्ग्रहे शब्दखण्डः अस्ति, अनुमानखण्डः अस्ति। अतः इदानीम् अस्मिन् वर्षे कः भागः भवतु इति निर्णयः क्रियमाणः अस्ति। तदा कश्चन वदति शब्दखण्डः एतस्मिन् वर्षे पठ्यविषयः अस्ति, अस्तु इति वा सा वदति। पठ्यम् इति अपशब्दः, पाठ्यम् इति प्रयोक्तव्यम्। पठधातुः हलन्तः, तस्मात् ऋहलोर्ण्यत् इति सूत्रेण ण्यत् प्रत्ययः। ण्यति आदिवृद्धिः। पठधातुः ण्यत् प्रत्ययः आदिवृद्धिः भवति चेत् पाठ्यम् इति रूपं सिद्धं भवति। ण्यति सति पठ्यम् इति रूपं कथमपि न भवति। यत् प्रत्यये कृते तु स्यात् कदाचित्, न वयं ण्यत् प्रत्ययं न कुर्मः, यत् प्रत्ययं कृत्वा पठ्यम् इति साधयामः इति भवन्तः वदेयुः। यत् प्रत्यये कृते तु स्यात्, किन्तु यत् अजन्तात् विहितः, अचो यत् इति सूत्रेण। अत्र पठ धातुः अस्ति, हलन्त धातुः अस्ति। धातुरयं न अजन्तः, अतः यत् न भवति। तस्मात् पठ्यम् इति अपशब्दः एव। छात्रैः यत् पठ्यते तत् पठ्यपुस्तकम्, अध्यापकैः यत् पाठ्यते तत् पाठ्यपुस्तकम् इति चिन्तनमपि असाधु एव। कस्यचित् एतादृशं व्याख्यानमस्ति। छात्रः यत् पुस्तकं गृहीत्वा स्वयं पठति तत् पुस्तकं तु पठ्यपुस्तकम्।
शिक्षकः यद् गृहीत्वा पाठयति तत् पुस्तकं पाठ्यपुस्तकम् एवं विभागः भवतु इति कस्यचित् वादः अस्ति। किन्तु छात्रः यत् पठति तदपि पाठ्यपुस्तकमेव, शिक्षकः यद् गृहीत्वा पाठयति तदपि पाठ्यपुस्तकमेव। कुत्रापि पठ्यपुस्तकम् इति शब्दस्य प्रयोगः न करणीयः इति ग्रन्थकारस्य आशयः अस्ति। अग्रिमे पृष्ठे 82तमे पृष्ठे प्रथमं वाक्यं संस्कृतस्य विकासः पन्थाह्वानरूपेण तिष्ठति। इदानीन्तनकाले संस्कृतस्य विकासः भविष्यति वा न वा इति अस्माकं संशयः भवति। संस्कृतस्य विकासः इत्येषः अस्माकम् एका चुनौती अस्ति इत्यर्थे। अतः संस्कृतस्य विकासः पन्थाह्वानरूपेण तिष्ठति इति प्रयोगः क्रियते। पन्थाह्वानम् इति अपशब्दः, स्पर्धाह्वानम् इति वक्तव्यम्, अथवा शब्दान्तरं वा प्रयोक्तव्यम्। अन्यः कः शब्दः अस्माभिः निर्णयः करणीयः, अन्यः कोऽपि शब्दः प्रकारान्तरेण अस्माभिः वक्तव्यं भवेत्। स्पर्धाह्वानम् इति वा वदेम, अन्येन केनचित् क्रमेण वा वदेम। वस्तुतः वाक्यान्तरेणैव अभिप्रायस्य अस्य आविष्करणं वरं भवेत्। पन्थाह्वानशब्दं परित्यज्य एव मार्गान्तरेण वदामः चेदेव उत्तमम्। किमर्थं पन्थाह्वानम् इति न वक्तव्यम् इति चेत् पथि नाम मार्गे आह्वानं, पथि आह्वानं पन्थाह्वानम् इति वक्तुः इच्छा अस्ति चेत् पथि नाम मार्गे आह्वानम् इति विग्रहेतु पथ्याह्वानम् इति स्यात्। यदि तथा एव साधयितुम् इच्छति, पथि शब्दः आह्वान शब्दः तयोर्मध्ये समासं करोति चेत् सन्धिरपि भवति, पथ्याह्वानम् इति भवति। पथ्याह्वानम् इति स्यात्, न तु पन्थाह्वानम्। अकारान्तः पन्थ शब्दः संस्कृते नास्ति। मुख्येषु कोशेषु तु न दृश्यते। पन्थः इति अकारान्तः शब्दः अस्ति इति न दृश्यते। नकारान्तस्य पथिन् शब्दस्य प्रथमैकवचनान्तं रूपं पन्थाः इत्यस्ति। तस्मात् यदि तेन शब्देन पथि शब्देन सह एव समासः कर्तुम् इष्यते तर्हि पथ्याह्वानम् इति वक्तव्यम्। समासः सर्वदापि प्रातिपदिकेन सह क्रियते, तस्मात् कारणात् पथ्याह्वानम् इति वक्तव्यं भवति। तस्मात् स्पर्धाह्वानम् इति प्रयोगः वरम्। यदि तस्मात् शब्दात् न सन्तोषः तर्हि शब्दान्तरं प्रयुज्यताम्। पन्थाह्वानम् इति तु अपशब्दः एव इति ग्रन्थकारस्य निर्णयः अस्ति। तर्हि एतद्यदि अङ्गीक्रियते, पथसञ्चलनम् इति शब्दः अपि असाधुः एव भवति। प्रातिपदिकं तु पथिन् अस्ति, नकारः गच्छति चेदपि पथिसञ्चलनम् इति भवति, न तु पथसञ्चलनम्। किन्तु केचन वदन्ति, मया श्रुतम्, अन्यस्मिन् कस्मिंश्चित् कोशे पथशब्दोऽपि अस्ति दृष्टः इति वदन्ति। यदि तादृशः शब्दः अपि अस्ति, प्राचीनः प्रयोगः अस्ति, तर्हि वयं स्वीकर्तुं शक्नुमः। अन्यथा तु पथिसञ्चलनम् इति प्रयोगः एव श्रेयसे इति ममापि आशयः। एतावदुक्त्वा अद्यतनं पाठं समापयामि। नमो नमः।